अथ श्रीविष्णुविजयस्तोत्रम्। देवा ऊचुः नतः स्मः विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गतः स्मः। नमो नमो मत्स्यवपुर्धराय नमस्तुते कच्छपरोपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमस्तुते क्षत्रविनाशनाय रामाय रामाय दशाश्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। नुसूदितोऽयं हृदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार शवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पातातमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि तमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परमजीवजीवसीस यत् किञ्चिभूतं न भवेस्य रूपं प्रवर्तमानं च तथैव रूपं सर्वं तमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येय भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनः तेनागतः स्मः शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोकशः तुष्टोऽस्मि देवा भद्रं यो युष्मत् स्तोत्रेण साम्प्रतं यम इदं प्रपठेद्भक्त्या विजयस्तोत्रम् आदरात् न तस्य दुर्लभं देवास्त्रिशूले क्वेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तिनम् अतः परं महाज्ञानं न भूतं न भविष्यति। नतः स्मः विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं
यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गताः स्मः। नमो नमो मत्स्यवपुर्धराय नमस्तु ते कच्छपरोपधारिणे। नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमस्तु ते क्षत्रविनाशनाय रामाय रामाय दशाश्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो। नमस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये। नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। नुसूदितोऽयं ह्रदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः। यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार। शवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव। पातातमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। तमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परमजीवजीवसीस। यत्किञ्चिभूतं न भविष्यरूपं प्रवर्तमानं च तथैव रूपं। सर्वं तमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित्। अस्तीति नास्तीति च भेदनिष्ठं त्वय्येयभातं सदसत्स्वरूपं। ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः। ऋते भवत्पादपरायणं जनः तेनागतः स्मः शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोकशः तुष्टोऽस्मि देवा भद्रं यो युष्मत् स्तोत्रेण साम्प्रतं। यम इदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिशूले क्वेषु किञ्चन। गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। नतः स्मः विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं। यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गताः स्मः। नमो नमो मत्स्यवपुर्धराय नमस्तु ते
नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमस्तुते क्षत्रविनाशनाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो। नमस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय। नुसूदितोऽयं हृदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार। शवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव। पाता तमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। तमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण न ते परमजीवजीवसि स। यत् किञ्चिभूतं न भविष्यरूपं प्रवर्तमानं च तथैव रूपं। सर्वं तमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित्। अस्तीति नास्तीति च भेदनिष्ठं त्वय्येय भातं सदसत्स्वरूपं। ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः। ऋते भवत्पादपरायणं जनः तेनागतः स्मः शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोकशः तुष्टोऽस्मि देवा भद्रं यो युष्मत् स्तोत्रेण साम्प्रतं। यम इदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिशूले क्वेषु किञ्चन। गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्। अतः परं महाज्ञानं न भूतं न भविष्यति। नतः स्मः विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं। यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गतः स्मः। नमो नमो मत्स्यवपुर्धराय नमस्तुते कच्छपरोपधारिणे। नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमस्तुते क्षत्रविनाशनाय
रामाय रामाय दशाश्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय नुसूदितोऽयं ह्रदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार शवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पातातमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि तमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परमजीवजीवसि स यत् किञ्चिभूतं न भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं तमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येय भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनः तेनागतः स्मः शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोकशः तुष्टोऽस्मि देवा भद्रं यो युष्मत् स्तोत्रेण साम्प्रतं यम इदं प्रपठेद्भक्त्या विजयस्तोत्रम् आदरात् न तस्य दुर्लभं देवास्त्रिशूले क्वेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति नतः स्मः विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गतः स्मः नमो नमो मत्स्यवपुर्धराय नमस्तु ते कच्छपरोपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमस्तु ते क्षत्रविनाशनाय रामाय रामाय दशाश्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमस्तु बुद्धाय च दैत्यमोहिने
मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्तिरूपं त्वसुराभवाय नुसूदितोऽयं हृदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार शवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पातातमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि तमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परमजीवजीवसि स यत्किञ्चिभूतं न भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं तमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येयभातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनः तेनागतः स्मः शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोकशः तुष्टोऽस्मि देवा भद्रं यो युष्मत् स्तोत्रेण साम्प्रतं यम इदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिशूले क्वेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति नतः स्मः विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गतः स्मः नमो नमो मत्स्यवपुर्धराय नमस्तु ते कच्छपरोपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमस्तु ते क्षत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान्
विभर्ति रूपं त्वसुराभवाय नुसूदितोऽयं हृदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार शवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पातातमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि तमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परमजीवजीवसि स यत् किञ्चिभूतं न भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं तमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येयभातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनः तेनागतः स्मः शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोकशः तुष्टोऽस्मि देवा भद्रं यो युष्मत्स्तोत्रेण साम्प्रतं यम इदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिशूले क्वेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तिनम् अतः परं महाज्ञानं न भूतं न भविष्यति नतः स्मः विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गतः स्मः नमो नमो मत्स्यवपुर्धराय नमस्तु ते कच्छपरोपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमस्तु ते क्षत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्ति रूपं त्वसुराभवाय नुसूदितोऽयं हृदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान्
इदमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार शवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता तमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि तमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परमजीवजीवसि स यत्किञ्चिभूतं न भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं तमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येयभातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनः तेनागतः स्मः शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोकशः तुष्टोऽस्मि देवा भद्रं यो युष्मत् स्तोत्रेण साम्प्रतं यम इदं प्रपठेद्भक्त्या विजयस्तोत्रम् आदरात् न तस्य दुर्लभं देवास्त्रिशूले क्वेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति नतः स्मः विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वे शरणं गतः स्मः नमो नमो मत्स्यवपुर्धराय नमस्तु ते कच्छपरोपधारिणे नमः प्रकुर्मश्च नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमस्तु ते क्षत्रविनाशनाय रामाय रामाय दशास्यनाशिने प्रलम्बहन्त्रे सितवाससे नमो नमस्तु बुद्धाय च दैत्यमोहिने मलेच्छान्तकायापि च कल्किनान्ये नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् विभर्तिरूपं त्वसुराभवाय नुसूदितोऽयं हृदुना किल त्वया दैत्यो हिरण्याक्ष इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरश्चकार शवे त्वया देवहितार्थमेव निपातितो देवधर प्रसीद
त्वमस्य विश्वस्य विसर्गकर्ता ब्रह्मेण रूपेण च देवदेव पाता तमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि तमेव कालाग्निहरश्च भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परमजीवसी स यत् किञ्चिभूतं न भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं तमेवासि चराचराख्यं न भाति विश्वं त्वदृतेन किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येय भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुमर्हत्यविपक्वबुद्धिः ऋते भवत्पादपरायणं जनः तेनागतः स्मः शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवोकशः तुष्टोऽस्मि देवा भद्रं यो युष्मत् स्तोत्रेण साम्प्रतं यम इदं प्रपठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिशूले क्वेषु किञ्चन गवां शतसहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनाच्छ्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तिनम् अतः परं महाज्ञानं न भूतं न भविष्यति।